अद्य केऽपि अनुवदन्ति वा अथवा अनुवदन्ति कण्ठस्थीकरणं श्रावयन्ति वा अथवा पारायणं कर्तुम् इच्छन्ति चेत् कर्तुम् अर्हन्ति केऽपि सन्ति वा यदि अन्ये केऽपि न सन्ति तर्हि सुमती भगिनी वक्तुम् अर्हन्ति नमस्ते महोदय, वदामि किम्? आमाम् आम् नारायण, धातुसम्बन्धे प्रत्ययाः क्रियासमभिहारे लोट् लोटौ हि स्वौवाच तद्ध्वमोः समुच्चये अन्यतरस्याम् यथाविध्यनुप्रयोगपूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ्लङ् लिटः लिङर्थे लेट् उपसंवादाशङ्कयोश्च तुमर्थे से सेन से असेन से कसेन अध्यै अध्यै कध्यै कध्यै शध्यै शध्यै तवै तवेन तवेनः प्रयै रोहिष्यै अव्यथिष्यै तुमर्थे से तुमर्थे से सेन असे असेन से कसेन अध्यै अध्यै कध्यै कध्यैन शध्यै शध्यैन तवै तवेन तवेनः अध्यै अध्यैन नकारः अस्ति तुमर्थे से सेन असे असेन से कसेन अध्यै अध्यैन कध्यै कध्यैन शध्यै शध्यैन तवै तवेन तवेनः अधुना हाँ, परंतु आदौ से तुमर्थे से सेन से सेन से कसेन इति असे असेन नाम सर्वं संयोज्य उच्यते चेत् अत्र कस्मात् क्लेशः अनुभूयते। प्रयै रोहिष्यै अव्यथिष्यै दृशे विख्ये च शकिनमुल्कमुलौ ईश्वरे तोऽसुङ्कसुनौ कृत्यार्थे तवैकेन केन यत्वनः अवचक्षे च भावलक्षणे स्थें क्रीं वदिचरिहुतमिजनिभ्यस्तोऽसुन सृपितृतोऽकसुन अलङ्खल्वो प्रतिषेधयो प्राचां त्वा उदीचामाङो व्यतिहारे परावरयोगे च समानकर्तृकयो पूर्वकाले आभीक्ष्णेन मुल्च न यद्यनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे क्रियखमुय स्वादुमिनमुल् अन्यथैवं कथमित्थं सुसिद्धा प्रयोगश्चेत् यथा तथयोरसूया प्रतिवचने कर्मणि दृशिविधो साकल्ये यावति विन्दजीवोः चर्मोदरयो पूरेः वर्ष प्रमाण ऊलोपश्चास्यान्यतरस्यां चेलेक्नोपेः निमूल समूलयो कषः शुष्कचूर्ण रूक्षेषु पिशः समूलाकृत जीवेषु हन्त्रिग्रहः करने हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे पुषः अधिकरणे बन्धः संज्ञायां कर्तृर्जीवपुरुषयोर्न शिवोः ऊर्ध्वे शिपूरोः उपमाने कर्मणि च कषादिषु यथा विध्यनुप्रयोगः उपदंशस्तृतीयायां हिंसार्थानां च समानकर्तृकानां समानकर्मकानां सप्तम्यां चोपपीडरुद्धकर्षः समासत्तौ प्रमाणे च अपादाने परीप्सायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च ऋषिपतिपतिस्कन्दां व्याप्यमाना सेव्यमानयोः अस्य तितृषो क्रियान्तरे कालेषु नाम्न्या दिशि ग्रहोः अव्यये यथाभिप्रेथाख्याने क्रियत्वानमुलौ तिर्यच्यपवर्गे स्वाङ्गे तस्प्रत्यये कृभ्वोः नाधार्थप्रत्यये च्यर्थे शकदृशज्ञाग्लाघटरभलभक्रमसहार्हास्त्यर्थेषु तुमुन् पर्याप्तिवचनेष्वलमर्थेषु कर्तरि कृत् भव्यगेय तिर्यच्यपवर्गे स्वाङ्गे तस्प्रत्यये कृभ्वोः नाधार्थप्रत्यये च्यर्थे तूष्णीमिभुवः अन्वच्यानुलोम्ये शकदृशज्ञाग्लाघटरभलभक्रमसहार्हास्त्यर्थेषु तुमुन् पर्याप्तिवचनेष्वलमर्थेषु कर्तरि कृत् भव्यगेयप्रवचनीयोपस्थानीयजन्याप्लाव्यापात्या वा लक्कर्मणि च भावे चाकर्मकेभ्यः तयोरेव कृत्यर्थः खलर्थाः आदिकर्मनिर्थः कर्तरि च
गत्यर्थकर्मकश्लिशशीङ्स्थासवसजनरुहजीर्यतिभ्यश्च दाशगोघ्नौ सम्प्रदाने गत्यर्थ इति किं किं आदिकर्मणि पठतु तः कर्तरि च अग्रे आदिकर्मणि कर्तरि च गत्यर्था कर्मकश्लिशशीङ्स्थासवसजनरुहजीर्यतिभ्यश्च सम्यक् कृतम् ओके दाशगोघ्नौ सम्प्रदाने भीमादयोपादाने ताभ्यामन्यत्रो नादयः तोधिकरणे द्रव्य तोधिकरणे च द्रव्य गति प्रत्यवसानार्थेभ्यः लस्य तिप्तस्थमिवस्मस् तातांझत्थासाथां त्वम् इड्वहि महिं कितात्मने पदानां टेरे तासस्य लिटस्तझयोरे शिरे परस्मै पदानां नलत्थुसु स्थलत्थुसनल्वमाः विदोलटोवा ब्रुवपञ्चमन किं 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 किञ्चित् मन्दं वदतु कुत्रापि धावित्वा गन्तव्यं न पिता आत्मने पदानां टेरे अग्रे पितात्मने पदानां टेरे थासस्य लिटस्तझयोरे शिरेच परस्मै पदानां नलतुसु स्थलतुसनल्वमाः विदोलटोवा ब्रुव पञ्चानामादिताहो ब्रुवः लोटो लङ्वत् एरुः सेर्यपिच्च वा छन्दसि मेर्निः आमेतः सवाभ्यां वामौ आडुत्तमस्य पिच्च एत ऐ लेटो डाटौ आत ऐ वैतोऽन्यत्र इतश्च लोप परस्मैपदेषु सौत्तमस्य नित्यङ्गितः इतश्च तस्थस्थमिपां तान्तं तामः लिङ्गस्ययुट् व्यासुत् परस्मैपदेषु उदात्तो ङिच्च किदाशिषि झस्यरन् इटोत्सुत्थितोः झेर्जुस् सिजभ्यस्तविदिभ्यश्च आतः तिङ् अतः लङ्शाकटायनस्यैव द्विषश्च तिंशित् सार्वधातुकम् आर्धधातुकं शेषः लिच्च लिङाशिषि छन्दस्युभयता धातुसम्बन्धे समानाधिकरणे स्वाङ्गे लिठस्थतस्थस्थमिपां सप्तदश कण्ठस्थीकरणं कृतं भगिनि परन्तु नाम स्मरणं सम्यगस्ति भवत्याः तत्र संशयः नास्ति द्वित्र इतस्ततः भवति परन्तु पुनः पृष्ठे सति भवती सम्यक् करोति तत्र संशयः नास्ति परन्तु भवत्या इतोपि यत्र उपध्मानीयः अस्ति एवं जिह्वामूलीयः अस्ति तत्र उच्चारणं सम्यक् कर्तव्यं ब्रुवः इत्यत्र ब्रुवः पञ्चानाम् इति न श्रूयते उच्चारणं तथा सम्यक् न कृतं नाम गतपर्यायेपि भवत्या अयमेव पादः श्रावितः अस्ति पुनः अवसरः कस्मात् प्रदत्तः भवती सम्यक् कुर्यात् इति कृत्वा एवञ्च भवत्या कर्तव्यः पुनः पुनः कथनेन न भवति भवत्या किं सावधानम् एते वर्णाः अत्र सन्ति यथा यथा विध्यनुप्रयोगः पूर्वस्मिन् यत्र यत्र विसर्गः अस्ति अग्रे पकारः अथवा ककारः अस्ति तत् सूत्रं पुनः पुनः उच्चारयित्वा स्वयम् उच्चार्य स्वयं शृणोतु येन भवत्याः अभिवर्धनं भवति न तु पुनः पुनः नाम कथनेन भवति स्मरणं सम्यक् भवति तेन सह भवत्या अत्रापि अवधानं दातव्यं यदा उच्यते एकं कार्यं करोतु यद्वदति पुनः भवती एव रेकार्डिङ्ग् करोतु कृत्वा शृणोतु कः व्यत्यासः जायमानः अस्ति तदेव करोमि प्रतिदिनं तदेव कुर्वन्ती अस्मि अपि अवश्यम् एतत् यदत् किं नाम महाप्राणककार यदस्ति उपमान उपध्मानीय जिह्वामूल्य न आगच्छति बहु प्रयत्नं करिष्यामि न आगच्छति इति नास्ति आगच्छति भवत्याः मनसि अस्ति नागच्छति इति तत् नाम मनसः निष्कासयतु तेन सह पुनः अभ्यासं करोतु नाम शृणोतु अन्येषाम् उच्चारणं शृणोतु स कथञ्चित् पाठितवन्तः सन्ति तस्य रेकार्डिङ्ग् तु उपलभ्यते श्रुत्वा अभ्यासं करोतु दोषः अत्र क्रियमाणः अस्ति इति ज्ञानम् अस्ति इति उत्तमम् अनन्तः दोषः समीकर्तव्यः इत्यत्र प्रयत्नमपि स्यात् अद्य नकारः कथम् आसीत् मूर्धन्यनकारः क्वचित् सम्यग् उच्यते सर्वत्र न सम्यग् उच्यते तत्र अभ्यासः कर्तव्यः सर्वत्रापि नकारः नकारात्मनैव उच्चारणीयः कुत्रचित् सावधानम् उच्चार्यते कुत्रचित् न उच्चार्यते भवती एव श्रुत्वा अभ्यासं
प्रयत्नः अस्तु उत्तमः। महोदय, धन्यवादः धन्यवादः, रत्नश्री भगिनी भगिनी नमो नमः। नमो नमः। कण्ठस्थीकरणं वा अथवा पारायणं करोति? पारायणम्। क्षणमेकम्, अस्तु आरम्भं करोतु। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः धातुसम्बन्धे प्रत्ययाः क्रियासमभिहारे लोट् लोटौ हि स्वौ वाचतध्वमोः समुच्चयेऽन्यतरस्यां यथा विध्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लङ् लिटः लिङर्ते लेट् उपसंवादाशङ्कयोश्च तुमर्थे सेन सेन से कसेन ध्यै अध्ययन कध्यै कध्यैन शध्यै शध्यैन तवै तवेन तवेन है त्रयै रोहिष्यै अव्यथिष्यै दृशे विख्ये च शकि नमुल कमुलौ ईश्वरे तो सुनक सुनौ कृत्यार्थे तवै केन केन यः त्वनः अवचक्षे च भावलक्षणेस्तेन क्री वदिचरिहुतमि जनिभ्यस्तोसुन् सुपितृदोकसुन् अलङ्खल्वो प्रतिषेधयोः प्राचामुक्त्वा उदीचामाङ्गो व्यतिहारे परावरयोगे च समानकर्तृकयोः पूर्वकाले आभीक्ष्णे न मुल्च न यद्यनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे क्रियः कमुहि स्वादुमि नमुल् अन्यथैवं कथमित्थं सिद्धा प्रयोगश्चेत् यथा ततयोरसूया प्रतिवचने कर्मणि दृशिविदोः साकल्ये यावति विन्दजीवोः चर्मोदरयोः पूरेः वर्षप्रमाण ऊलोपश्चास्यान्यतरस्यां चेलेख्नोपेः निमूलसमूलयोः कषः शुष्कचूर्णरूक्षेषु पिशः समूलाकृतजीवेषु हन्त्रि ग्रहः करणे हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे पुषः अधिकरणे बन्धः तावदेव। सम्यक् भगिनि, धन्यवादः। धन्यवादः। अन्ये केऽपि सन्ति वा? अस्तु, यदि केऽपि न सन्ति तर्हि मङ्गलं कुर्मः।